तवस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमान्यत्नमास्थाय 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 दुःखक्षयकरो भव।